त्याज्यं न धैर्यं विधुरेऽपि काले धैर्यात् कदाचित् स्थितिमाप्नुयात् सः। धैर्यानुपालन पुरस्सरं जीवनं यापयितुम् आत्मप्रेरिताः प्रियाः श्रोतृवृन्दाः, संस्कृत साप्ताहिकी कार्यक्रमे अस्मिन् भवताम् हार्दिकम् अभिनन्दनम्। इयम् अहं लता, कार्यक्रमस्य उद्घोषिका। सुभाषितेन तावत् समारभामहे कार्यक्रमम्। तर्हि मधुर ध्वनिलययुतं सुभाषितं प्रस्तौति दिव्यानन्द झाः। संतोषामृत तृप्तानां यत् सुखं शान्तिरेव च, न च तद्धनलुब्धानां इतश्चेतश्च धावतां। संतोष के अमृत से तृप्त व्यक्तियों को जो सुख और शांति मिलती है, वह सुख शांति धन के पीछे इधर उधर भागने वालों को नहीं मिलती। मित्राणि, प्रसंगाख्ये अग्रिमे प्रक्रमे नरेन्द्र दत्त सेमवालेना श्रूयन्ताम् स्तुति परकान् श्लोकान्। नैव तस्य कृते नार्थो न कृते नेह कश्चन, न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्तः सततम् कार्यं कर्म समाचर, असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः, लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठः तत्तद्देवेतरो जनः, स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। संस्कृतानुरागिणः श्रोतारः, सम्प्रति तु अग्रे सरामः एतत् साप्ताहिकं घटनाक्रमम् अभिज्ञातुम्। चलामस्तावत् सुषमा कुमारीं प्रति। प्रधानमन्त्रिणा नरेन्द्र मोदिना गुजरात राज्ये भुजक प्रदेशे के पटेल इति नामधेयस्य अति सौविध्ययुत चिकित्सालयस्य लोकार्पणं विहितम्। दक्षिण पश्चिम प्राइवेट कालं वर्षेस्मिन् सामान्य स्तरे एव भविष्यति। देशे खनिजोत्पादने विगत वर्षोधिक वृद्धिः समाकलितास्ति। प्रभोः ईशु धर्मावलम्बी ईसाई जनाः गुड फ्राइडे इति दिवसः परिपालिताः। आवासहीनानां बालकानां क्रिकेट विश्व चषक स्पर्धा आगामी वर्षे समायोजयिष्यते। उपराष्ट्रपतिः एम वेंकैया नायडुः उत्तर प्रदेशे द्विदिवसीय यात्रामुद्दिश्य सम्प्राप्तवान्। प्रधानमन्त्रिणोक्तं यत् भारतदेशः लोकतन्त्रस्य जननी मान्यते। समयानुसारेण परिवर्तनं भारतीय लोकतन्त्रस्य प्रमुखा विशेषता विद्यते। मित्राणि, आचार्यवराणां माहात्म्य परिचायकः अस्माकं कृते च भवति ज्ञान राशि परिपूर्णः अग्रिमः ज्ञान विज्ञानाख्यः प्रभागः। तर्हि साक्षात् कार्यक्रमे अस्मिन् संस्कृत जगतः एकेन मूर्धन्य विदुषा सह सुनील जोशी द्वारा साधितः संवादः अत्र प्रस्तूयते। अद्य अस्माभिः सार्धं सन्ति अनेक राष्ट्रियान्ताराष्ट्रिय सम्मानैः विभूषिताः एतादृशाः संस्कृत जगतः विभूतयः। भारतस्य संस्कृत भाषायाश्च कृतम् अस्ति प्रतिनिधित्वम् अमेरिका, जापान, थाईलैंड, मॉरिशस, रशिया, क्रोएशिया प्रभृतिषु देशेषु। आचार्याः नमामि, अभिनन्दामि, आकाशवाण्यां च स्वागतं करोमि भवद्भ्यः। आचार्य भारद्वाज वर्याः, वयं सर्वप्रथमं ज्ञातुम् इच्छामः यत् संस्कृत समुन्नयने दिल्ली विश्वविद्यालयस्य संस्कृत विभागस्य किमस्ति योगदानम्। यतोहि भवन्तः तस्य एव विश्वविद्यालयस्य पूर्वच्छात्राः, तत्रैव वरिष्ठाचार्याः, विभागाध्यक्षाश्च। यदा दिल्ली विश्वविद्यालयस्य स्थापना जाता, तस्मिन् दिवसे एव संस्कृत विभागस्यापि स्थापना जाता। कलासंकाये सर्वप्रथमः विभागः संस्कृत विभाग एव आसीत्। तदनन्तरं महामहोपाध्याय पण्डित लक्ष्मीधर कल्ला महोदया अस्य विभागस्य अध्यक्षरूपेण चयनिता जाता। ते सेंट स्टीफन महाविद्यालये संस्कृत विभागस्य आचार्याः आसन्। तेषां वैशिष्ट्यम् इत्थम् आसीत्,
संस्कृतेन सह तेषां पुरातत्व शास्त्रेपि यदा सिंधु सभ्यतायाः हड़प्पा सभ्यतायाः वा उद्घाटनं कृतं तत्रापि तेषां सन्निवेशः आसीत् मुख्य अभिक्रमे। तदनन्तरं यदा तैः अस्य विभागस्य आध्यक्ष्यं स्वीकृतं तदनन्तरं अस्य विभागस्य महिमा दिग्दिगन्त जाता। अनन्तरं रामदास महाविद्यालयस्य प्रोफेसर नरेन्द्रनाथ चौधरी महोदयः अस्य विभागस्य अध्यक्षा जाता। तदैव अस्य विभागस्य महाविद्यालयात् मुख्य विश्वविद्यालयस्य कलासंकाये अस्य विभागस्य स्थानान्तरणं जातम्। तदैव प्रोफेसर नरेन्द्रनाथ चौधरी महोदयः अस्य विभागस्य प्रथम आचार्यरूपेण अपि नियुक्ता जाता। ते च आसन् कलकत्ता विश्वविद्यालयस्य सुवर्णपदक प्राप्ताः शोधछात्राः। तेषां इन्द्रप्रस्थ आगमनेन अत्र विविधशास्त्राणाम् अध्ययनं च अध्यापनं च प्रारम्भरूपेण अत्र प्रतिष्ठा जाता। तदा इन 1960 अस्माकं विश्वविद्यालयस्य प्रथमः शोधछात्रः प्रोफेसर रामगोपाल महोदयः तेन शोधप्रबन्धः लिखितः। तदनन्तरं च द्वितीयः शोधछात्रः आसीत् प्रोफेसर टी एस रुक्मिणी महोदयः, तेन योगशास्त्रम् आश्रित्य स्वशोधकार्यं कृतम्। तदनन्तरम् अद्यपर्यन्तम् अस्य विभागस्य ये ये आचार्याः आसन् प्रोफेसर सत्यव्रत शास्त्री महोदयः, प्रोफेसर रसिक बिहारी जोशी महोदयः, प्रोफेसर वाचस्पति उपाध्याय महोदयः, तत्र वर्तते समृद्धः आचार्य परम्परा। आचार्य भारद्वाज वर्याः भवद्भिः दिल्ली विश्वविद्यालयस्य स्वर्णिम कालः उक्तः, अतः सौवर्णिकं भविष्यं च संस्कृत छात्राणां कथं भवेत्, कथं च तेषां सर्वक्षेत्रेषु सर्वग्राह्यता भवेत् इत्यस्मिन् विषये सन्ति भवतां के विचाराः। अत्र संस्कृत विषये तत्र पक्षद्वयम्। एकः पक्षः वर्तते किं संस्कृतं संस्कृतभाषारूपेण ग्रहणीयम्, अथवा संस्कृतभाषायां या विगतसहस्राब्दी वर्षेषु या ज्ञानविज्ञानपरम्परा तत्र डॉक्युमेंटेड्, तस्याः अध्ययनं कर्तव्यम्। अस्माकं संस्कृतज्ञानां दायित्वमिदं वर्तते यत् संस्कृतभाषाज्ञानसहितम् अस्माभिः संस्कृतस्थ यानि वर्तन्ते ज्ञानविज्ञानात्मकशास्त्राणि तेषामपि प्रचारः प्रचारश्च भवेत्। अत्र एकः पक्षः संस्कृतभाषायाः प्रचाररूपेण संस्कृतं भाषारूपेणैव ग्राह्यति, तत्र शास्त्राणाम् उपेक्षा भवति। किन्तु अस्माकं मते उभयोर्पक्षयोर्मध्ये समन्वयपूर्वकम् अस्माभिः यदि संस्कृत प्रचारः प्रसारः संवर्धनं च क्रियते तर्हि अस्माकं छात्राणां कृते आजीविका प्रश्नस्य प्रश्नः एव न आगमिष्यति। सत्यम् उक्तं भवद्भिः। आचार्य भारद्वाज वर्याः, वस्तुतः भवतां विचाराः अनुभव सिद्धाः, संस्कृत शिक्षण नीति निर्माणे च सन्ति सहायकाः। मान्याः स्वतन्त्रतायाः अमृत महोत्सव प्रसंगे च अहम् इदम् अपि ज्ञातुम् इच्छामि यत् संस्कृतज्ञानां स्वातन्त्र्यार्थे किम् आसीत् अवदानम्, महात्मगान्धीनां च कीदृशाः आसन् संस्कृतसम्बद्धविचाराः, यतोहि भवन्तः प्राचीनदार्शनिकशास्त्रैः सह महात्मगान्धीदर्शनकथने अपि सन्ति विलक्षणवक्तारः। यदा अस्माभिः ऐतिहासिकदृष्ट्या अस्य स्वतन्त्रता आन्दोलनस्य विषये विचारः क्रियते, यदा अत्र रेनेसा पीरियड् पुनर्जागरणकाल, तस्यापि प्रारम्भः संस्कृतज्ञैरेव कृतम्। तत्र राजा राम मोहन रॉय महोदयेन उपनिषदां ज्ञानम् आश्रित्यैव ब्राह्मसमाजस्य प्रार्थना समाजस्य वा देशस्य विभिन्नेषु भागेषु स्थापना कृता। तदनन्तरं बंकिमचन्द्रचटर्जी महोदयेन अपि कृष्णावतार इति कथाम् आश्रित्य तत्र राष्ट्रिय चेतनायाः उद्घोषः कृतः। तदनन्तरं यदा लोकमान्य तिलक महोदयः केन नेतृत्वं कृतम् अस्य राष्ट्रस्य, तेनापि वेदज्ञानम् आश्रित्य गीताज्ञानम् आश्रित्य प्रस्थानत्रयी ज्ञानम् आश्रित्यैव तेन आन्दोलनस्य नेतृत्वं कृतम्। तदनन्तरं च यदा महात्मा गान्धी महोदयः अत्र समागतः इन 1915, तैरपि भारतीय ज्ञान विज्ञान परम्पराम् आश्रित्यैव स्वकीय सत्याग्रह आन्दोलनस्य असहयोग आन्दोलनस्य च नेतृत्वं कृतम्। अद्य ये जनाः कथयन्ति यत् महात्मा गान्धी महोदयस्तु तत्र
वैदेशिक विचारैः प्रभाविता आसन् नहीं तेषां दृष्ट्यां यदि भारतस्य यद् आसीत् स्वर्ण कालिक रूपेण तस्य यदि पुनः प्रतिष्ठा भवितुम् अर्हति तर्हि एक एव मार्गः आश्रितव्यः तत्किम् अत्र भारतवर्षे या परंपरा वर्तते इंडिजिनियस नॉलेज सिस्टम अथवा अस्माकं प्राकतन या परंपरा आसीत् अस्य समाजस्य संचालनाय ज्ञान विषये विज्ञान विषये अथवा आर्थिक क्षेत्रेपि तत्र सर्वत्र गांधी मतानुसारं भारतीय ज्ञान राशिम आश्रित्येव अस्माभिः भवितव्य ये विषयाः सन्ति तेषां निर्धारणं कर्तव्यम् यतोहि विगत सप्तति वर्षेषु अस्माभिः यूरोसेंट्रिक अथवा अमेरिका सेंट्रिक दृष्ट्या पाश्चात्य दृष्ट्या अस्माकं भारतीय जीवनस्य सर्वे विषयाः अस्माभिः उद्घोषिताः विचारिताः तेनैव अत्र अद्य वर्तते अराजकता यतोहि अस्माकं भारतीय समाजः मूलतः वैदिक समाज एव वैदिक परंपरासु एव ते सर्वे निवसन्ति व्यवहरन्ति तेषां मूलोच्छेदनं कृत्वा अत्र पाश्चात्य दृष्ट्या यदा भवद्भिः अस्माकं विदेशनीति अस्माकं अर्थनीति अस्माकं वैधानिक नीति सर्वेषां यदि संचालनं भवति तेन किं भविष्यति तत्र भारतद्वयम् एकं तु वर्तते ये सन्ति आंग्लभाषायां परिनिष्ठिताः ते तु पाश्चात्य दृष्ट्यैव अस्य राष्ट्रस्य विकासः कर्तव्यः इति विचारयन्ते किन्तु महात्मा गांधी दृष्ट्या अथवा यदा अस्माभिः कथ्यते यदा स्वतंत्रता आंदोलनस्य अमृत महोत्सवे अस्माभिः किं विचारणीयम् अस्माभिः एतद् विचारणीयम् यद् अस्य राष्ट्रस्य पुनर्जागरणकाले अस्य राष्ट्रस्य स्वतंत्र आंदोलन काले यानी मूल्यानि वैदिक मूल्यानि राष्ट्र मूल्यानि राष्ट्रस्य विकास प्रकृतिम् ये निर्दिशन्ति के सन्ति अथवा कानि सन्ति तत्वानि तत्सर्वं भारतीय ज्ञान विज्ञान परंपरा या संस्कृत निष्ठा वर्तते तत्ताम् आश्रित्यैव अस्य राष्ट्रस्य कल्याणं भवितुम् अर्हति निश्चयेन आचार्यः भवतां संस्कृत मूलया विचारसरण्या विपुलानुष्ठितेन अध्यापन प्रशासन कर्मणा च सन्ति सत्प्रेरिताः युवानः संस्कृत छात्राः अधिदेशम् अद्य भवद्भिः सह संजातेन अनेन विशिष्ट संवादेन अपि संस्कृत जगते भवति महान् सन्तोषः आकाशवाण्या सह विहित संवादाय स्वीकुर्वन्तु अस्मत् पक्षतः श्रोत्रीजन पक्षतश्च धन्यवाद वचांसि नमो नमः ओम शांति सम्मान्याः श्रोतृवृन्दाः साम्प्रतिके संस्कृत दिग्दर्शन प्रक्रमे अत्र जगति प्रवर्तमानाः विभिन्नाः संस्कृताधारिताः गतिविधयः प्रख्यापयिष्यन्ते पुरुषोत्तम शर्मा प्रस्तौति दिल्ली स्थे श्री लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालये योगतन्त्रागम केन्द्रेण मंगलवासरे एकदिवसीया राष्ट्रिया संगोष्ठी समायोजिता अस्यां संगोष्ठ्यां योगशास्त्रे आगम परिचर्चा विषये सम्मर्शो जातः स्वामी परमानन्द तीर्थ महोदयानां सान्निध्ये संगोष्ठी सम्पन्ना हैदराबाद स्थितेन उस्मानिया विश्वविद्यालयेन सर्ववैदिक संस्थानस्य संयुक्त तत्वावधाने त्रिदिवसीया राष्ट्रिया संगोष्ठी समायोज्यते महाकवेः श्रीभाष्यम् विजयसारथिवर्यस्य त्रिदिवसीयः सारस्वतोत्सवः गुरुवासरे समारब्धः दिल्लीस्थे श्रीलालबहादुरशास्त्री केन्द्रीय संस्कृत विश्वविद्यालये नूतन सत्रे प्रवेशाय सूचना प्रसारिता प्रवेशोत्सुकैः विद्यार्थिभिः विश्वविद्यालयस्य जालपुटे आवेदन सम्बद्धं विवरणं द्रष्टुं शक्यते प्रवेशपरीक्षायाः विवरणम् अपि तत्रैव प्राप्तुं शक्यते बुधवासरे महर्षि वेदव्यास प्रतिष्ठानेन वेदोत्सव कार्यक्रमः समायोजितः वेदोत्सवस्य उद्घाटन सत्रे रामटेक स्थितस्य कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर मधुसूदन पेन्नावर्यः अन्ये च विद्वांसः उपातिष्ठन् इदानीं तावत् सन्देशप्रदां कथां श्रोतुं वर्धामहे बालवल्लरी प्रक्रमं प्रति यत्र साधना शर्मा प्रस्तौति एकां बालकथां मन्ये कार्यक्रमे प्रसार्यमाणेन एतेन उपक्रमेण बालाः भूयोपि संस्कृतं संस्कृतिं च प्रति सम्प्रेरिताः भवेयुः बालाः अद्य भवन्तः एकां कथां श्रोष्यन्ति कथायाः शीर्षकः अस्ति वानरः मकरश्च एकस्मिन् नदीतीरे एकः जम्बूवृक्षः आसीत् तस्मिन् एकः वानरः प्रतिवसति स्म नद्यां तस्य एकं मित्रं मकरः अपि आसीत्
सः वानरः प्रतिदिनं तस्मै जम्बूफलानि ददाति स्म। एकदा मकरः कानिचित् जम्बूफलानि स्वपत्न्यै अयच्छत्। तानि खादित्वा सा स्वपतिम् अवदत्, भो प्रतिदिनं मधुराणि जम्बूफलानि खादित्वा तव वानरमित्रस्य हृदयं कियत् मधुरं स्यात्। तस्य हृदयं खादित्वा मम हृदयमपि अति मधुरं भविष्यति। तत् यदि मां जीवितुं द्रष्टुम् इच्छति तर्हि आनय शीघ्रं तस्य वानरस्य हृदयम्। मकरः स्वपत्न्याः वचनं श्रुत्वा विवशः वानरं प्रति गत्वा अवदत्, मित्र, प्रतिदिनं अहम् एव अत्र आगच्छामि, अद्य त्वम् अपि मम गृहम् आगच्छ। वानरः प्रत्युवाच, अहं तत्र कथं गन्तुं शक्नोमि? मकरः अवदत्, अलं चिन्तया, त्वं मम पृष्ठोपरि उपवेश, अहं त्वां नेष्यामि। यदा तौ नद्याः मध्यभागे स्थितौ तदा मकरः वानरम् अवदत्, मम पत्नी तव हृदयं खादितुम् इच्छति, अतः त्वां अहं गृहं नयामि। मकरस्य वचनेन वानरः भीतः किन्तु चतुरः वानरः शीघ्रम् अवदत्, रे मित्र, मम हृदयं तु वृक्षस्य कोटरे निहितम्, अतः त्वं शीघ्रं मां तत्र नय, अहं तुभ्यं हृदयं दास्यामि। मकरः वानरं पुनः तस्यावासम् आनीतवान्। चतुरः वानरः शीघ्रं कूर्दित्वा वृक्षस्य उपरि आरुहत्। पुनः उच्चैः हसित्वा वदत्, रे मूर्ख, किं हृदयं कदापि शरीरात् पृथक् भवति? त्वं मूर्खः असि। अतः एव उक्तम्, विश्वासो हि ययोर्मध्ये तयोर्मध्येऽस्ति सौहृदम्। यस्मिन्न वास्ति विश्वासः तस्मिन् मैत्री क्व सम्भवा। श्रोतारः, साम्प्रतं च सम्प्राप्तः ऐक्यभाव परिचायकः एकं भारतं श्रेष्ठं भारतम् इत्याख्यः प्रक्रमः। तावत् मुदिता वेतालः भाषात्रये शिक्षयति पञ्चवाक्यानि। प्रथमं वाक्यमस्ति, महाकवि कालिदासः न केवलं भारतस्य प्रत्युत विश्वस्य श्रेष्ठ कविः अस्ति। पहला वाक्य है, महाकवि कालिदास न केवल भारत के अपितु विश्व के श्रेष्ठ कवि हैं। मगही में, महाकवि कालिदास न केवल भारत के अपितु विश्वो के श्रेष्ठ कवि हल्थिन। द्वितीयं वाक्यमस्ति, महाकवि कालिदासस्य प्रतिभा सर्वतोमुखी अस्ति। दूसरा वाक्य है, महाकवि कालिदास की प्रतिभा सर्वतोमुखी है। मगही में, महाकवि कालिदास के प्रतिभा सर्वतोमुखी हले। तृतीयं वाक्यमस्ति, संस्कृत साहित्ये अयम् महाकविः अद्वितीय स्थानं धारयति। तीसरा वाक्य है, संस्कृत साहित्य में महाकवि कालिदास का अद्वितीय स्थान है। मगही में, संस्कृत साहित्य में महाकवि कालिदास के अद्वितीय स्थान है। चतुर्थं वाक्यमस्ति, महाकविः कालिदासः कवि कुलगुरुः इति कथ्यते। चौथा वाक्य है, महाकवि कालिदास को कवि कुलगुरु कहा जाता है। मगही में, महाकवि कालिदास के कवि कुलगुरु कहल जा है। पंचमं वाक्यमस्ति, विश्व साहित्ये कालिदासस्य तुलना शेक्सपियर इत्यनेन सह भवति। पांचवा वाक्य है, विश्व साहित्य में कालिदास की तुलना शेक्सपियर के साथ होती है। मगही में, विश्व साहित्य में कालिदास के तुलना शेक्सपियर के साथ होव है। धन्यवाद। सुहृत् श्रोतारः, अधुना आन्वीक्षिकी प्रभागे गतसप्ताहे घटिताः इतिहासगताः घटनाः स्मरिष्यन्ते। अप्रैल मासस्य एकविंशं तिथौ सिख गुरोः गुरुगोविंद सिंहस्य जन्मोत्सवः परिपाल्यते। पर्व एतत् गुरुपुरब नाम्ना प्रसिद्धः अस्ति। गुरुगोविंद सिंहः धार्मिक स्वतन्त्रतायै मुगलैः सह संघर्षं चकार। अप्रैल मासस्य एकविंशं एव तिथौ भारते प्रत्येकस्मिन् वर्षे राष्ट्रिय प्राशासनिक सेवा प्रशिक्षण दिवसः परिपाल्यते। दिवसायोजनस्य उद्देश्यं देशस्य प्रगतिम् आलक्ष्य सततं संलग्नानाम् अधिकारिणां योगदान स्मरणम् अस्ति। अप्रैल मासस्य द्वाविंशति दिनांके पृथ्वी दिवसः परिपाल्यते। पर्यावरणस्य संरक्षणम् उद्दिश्य जनजागरणाय दिवसोऽयम् आमान्यते। रीटेक। अप्रैल मासस्य द्वाविंशति दिनांके पृथ्वी दिवसः परिपाल्यते। पर्यावरणस्य संरक्षणम् उद्दिश्य जनजागरणाय दिवसोऽयम् आमान्यते। श्रोतारः, सम्प्राप्ता साम्प्रतं कार्यक्रमस्य उपसंहरण वेला। कार्यक्रम विषये भवतां प्रतिक्रियाः अवाप्य अतोऽपि सम्प्रेरिताः भवामः वयम्। तदर्थं भूरिशः धन्यवादाः समर्प्यन्ते अस्माभिः। प्रतिक्रिया प्रेषणाय अस्माकं ईमेल संकेतोऽस्ति संस्कृतसाप्ताहिकी SANSKRIT SAPTAAHIKEE
sanskritsaptahik@gmail.com। मान्याः संस्कृत साप्ताहिक्याः अनुशंसकाः, अस्माकम् अद्यतनी एषा संस्कृत यात्रा विरम्यते अधुना। अग्रिमे सप्ताहे पुनरेकवारं नवरंगरंजितं अंकमादाय उपस्थास्यामः। तावत् मंगलं भूयात्। नमो नमः।